श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डम् एकोनषष्टितमः सर्गः। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः भूयसमुपचक्राम वचनं वक्तुमुत्तरं सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रीणितं मनः आर्याया सदृशं शीलं सीताया प्लवगर्षभाः तपसा धारयेल्लोकान् क्रुद्धा वा निर्दहेदपि प्रकृष्टोऽसौ रावणो राक्षसेश्वरः यस्य तां स्पृशातो गात्रं तपसा न विनाशितं न तदग्निशिका कुर्यात् संस्पृष्टा पाणिना सति जनकस्य सुता कुर्यात् अक्रोधकलुषिता कलुषीकृता जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाकपीन् अस्मिन् निवङ्गते कार्ये भवतां च निवेदिते न्यायं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजो अहमेकोऽपि अपर्याप्तः स राक्षसानां पुरीं तां लङ्कां तरसा हन्तुं रावणं च स राक्षसम् किं पुनः सहितो वीरैर्बलवद्भिः कुतात्मभिः कृतास्त्रैः प्लवगैः शक्तैर्भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सह पुत्रं वदिष्यामि सहोदरयुतं युधि ब्राह्ममस्त्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे तान्यहं निहनिष्यामि विदामिष्यामि राक्षसान् भवतामभ्यनुज्ञातो विक्रमो मेरुनद्दितं मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा देवानपिरनेहन्यात् किं पुनस्तान् निशाचरान् भवतामननुज्ञातो विक्रमो मेरुनद्दितां सागरो अप्यतिव्यालेवेलां मन्दर प्रचलेदपि न जाम्बवन्तं समरे कम्पयेदरिवाहिनी सर्वराक्षससङ्गानां राक्षसाये च पूजिताः अलमेकोऽपि नाशाय वीरो वाली सुतः कपिः प्लवागस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽप्यवशीर्येत किं पुनर्युधि राक्षसाः सदेवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारं शंसन द्विविधस्य वा अश्विपुत्रौ महावेगावेतौ प्लवगसत्तमौ एतयो प्रतियोद्धारं न पश्यामि रणाजिरे पितामहं वरोत्सेकात् परमं दर्पमास्थितौ अमृतप्राशिना वेतौ सर्ववानरसत्तमौ अश्विनोर्माननार्थं हि सर्वलोकपितामहः सर्वावद्यत्वमत् अतुलम् अनर्योर्दत्तवान् पुरा सर्ववद्यत्वमतुलमनयोर्दत्तवान् पुरा वरोत्सेकेन मुक्तौ च प्रमत्य महतीं च मुं सुराणामृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतामेव हि संक्रुद्धौ सवाजिर
तत्कुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः। यमयैव निहता लङ्का दग्धा भस्मीकृता पुरी राजमार्गेषु सर्वेषु नाम विश्रावितं मया। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनापि पालितः। अहं कोसलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया। अशोकवनिकां वनिका मध्ये रावणस्य दुरात्मनः अधस्ताच्छिशपामूले साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघरेखा परिवृता चन्द्ररेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितम्। पतिव्रता च शुश्रोणी अवष्टद्वादा च जानकी अनुरक्ता हि वैदेही रामे सर्वात्मना शुभा। अनन्यचिन्ता रामेण पौलेमीव पुरन्दरे तदेकवासः संवीता रजोध्वज अवस्था तथैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता। सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिर्दृष्टासि प्रमदावने। एकवेणीधरादीना भर्तृचिन्तापरायणा अधशय्या विवर्णाङ्गी पद्मिनी वहिमोदये रावणाद्विनिवृत्तार्ता मर्तव्यकृतनिश्चया। कथञ्चिन् मृगशावाक्षी विश्वासुपपादिता ततः सम्भाषिता चैव सर्वमर्थं प्रकाशिता। रामसुग्रीवसख्यं च श्रुत्वापि प्रीतिमुपागता नियत समुदाचारो भक्तिर्भर्तरि चोत्तमां यन्नहन्ति दशग्रीवं समहात्मा दशाननः। निमित्तमात्रं रामस्तु वदे तस्य भविष्यति। सा प्रकृत्येव तन्वङ्गी तद्वियोगाश्वकर्षिता प्रतिपत् पाठशीलस्य विद्येव तनुतां गता। एवमास्ते महाभागा सीताशोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपकल्प्यताम्। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे एकोनषष्टितमः सर्गः।